सौशील्यभावितधिया भवता कथञ्चित् सञ्चादितानपि गुणान् वरदत्वदीयान् प्रत्यक्षयन्त्यविकलम् तव सन्निकृष्टाः पत्युस्त्विषामिव पयोदभृतान् मयूखान्। नित्यम् करीषति निराविलदृष्टयोऽपि सिद्धाञ्जनेन भवतैव विभूषिताक्षाः पश्यन्त्युपर्युपरि सञ्चरतामदृश्यम् माया निगूढमनपाय महानिधिम् त्वाम्। सद्यस्त्यजन्ति वरद त्वयि बद्धभावाः पैतामहादिषु पदेष्वपि भावबन्धम् कस्मै स्वदेत सुख सञ्चरणोत्सुकाय कारागृहे कनकशृङ्खलयापि बन्धः। अस्तीश दुःख विषदिग्धफलानुबन्धिनी आब्रह्मकीटमपराहत सम्प्रयोगे दुष्कर्म सञ्चय वशाद् दुरतिक्रमेण प्रत्यस्त्रमञ्जलिरसौ तव निग्रहास्त्रे। त्वद्भक्तिपोतमवलम्बितुमक्षमाणाम् पारम् परम् वरद गन्तुमनीश्वराणाम् स्वैरम् लिलङ्घयिषताम् भववारिराशिम् त्वामेव गन्तुमसि सेतुरभङ्गुरस्त्वम्।